नमो भगवते रुद्राय वं गं भूर्भुवस्सुरो पश्चिमदिग्भागे बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुरः वं यं नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च आनो निर्देशति निर्विदधरं सहस्रिणी विरूपाय यज्ञं वायो अस्मिन् अभिजिमाले स्वा योऽयं पादस्पतिभिर्सदानः नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च ॐ नमो भगवते रुद्राय यं वं भूर्भुवस्सुरो वायुर्विद्वायेनाधिकाराय रुद्राय नमः ॐ भूर्भुवस्सुरः तें सं नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च वयं सोमव्रते तव मनस्तोमोऽविप्रदः प्रजावन्तो महीमहि दिन्दाणि एव युगारुमन्ये नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च ॐ नमो भगवते रुद्राय सन्ते भूर्भुवस्सुरो उत्तरदिग्भागे हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुरः ॐ नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च जन्मवते भूमे वयं पूजामो यदा वेदसमासपदे रक्षिता आयुर्तत्सते नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च ॐ नमो भगवते रुद्राय शम्भुं भूर्भुवस्सुरो ईशानदिग्भागेनाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुरः रामं नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च अस्मे रुद्रामेन